सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। ॐ नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदाय प्रवर्तकेभ्यो मुनिभ्यो महद्भ्यो गुरुभ्यः। सुदिनम् अद्य साधारणतया संस्कृतज्ञाः सर्वे कारकप्रकरणम् इति जानन्ति, कानिचन सूत्राणि अपि जानन्ति। तत्रापि परीक्षार्थं सर्वे जनाः कारकप्रकरणस्य अध्ययनं कुर्वन्ति। तत्रापि केवलं केषाञ्चन मुख्यतमानां सूत्राणाम् उदाहरणानाम् एवञ्च अध्ययनं कुर्वन्ति। कारकप्रकरणं तु वयं जानीमः, किन्तु कारकप्रकरणस्य तत्त्वं केवलम् अत्र इदानीं यः विराजते अस्माकं पुरस्तात् अस्माकं प्रार्थनाम् अङ्गीकृत्य अस्माकं यशस्वी एतादृशाः व्याकरणशास्त्रस्य अध्ययनं ये कृतवन्तः आबाल्यात् ते तस्य तत्त्वं जानन्ति, कारकप्रकरणस्य तत्त्वं जानन्ति। आङ्ग्लभाषायां सिण्टाक्स् इति वदन्ति। सो दट् सिण्टाक्स् कारकप्रकरणम् एव व्यक्तीकरोति। तादृशस्य कारकप्रकरणस्य वैशिष्ट्यं व्याकरणविदुषः मुखात् इदानीं वयं शृणुमः। यशस्वी आगच्छतु, अस्मान् बोधयतु। धन्यवादाः। उस्मानिया विश्वविद्यालयस्थ संस्कृतपरिषदः निदेशकवर्याः आचार्याः के नीलकण्ठं महाभागाः एवं अस्य कार्यक्रमस्य निर्वाहकाः डॉक्टर जोशी संतोष कुमार महाभागाः एतेभ्यः धन्यवादान् उक्त्वा स्वकं विषयं प्रस्तौमि। ॐ ये त्रिसप्ताः पर्यन्ति विश्वा रूपाणि बिभ्रातः वाचस्पतिर्बलादेशां तन्वो अद्य दधातु मे। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। मान्याः कारकतत्त्वं शुश्रूषवः बुभुत्सवश्च किं नाम कारकं, कारकप्रकरणस्य महत्त्वं किम् इति विषयं समासेन उक्त्वा कारकभेदान् तस्मिन् विषये जायमानान् विभक्तिप्रत्ययाश्च ज्ञास्यामः। कारकप्रकरणस्य महत्त्वं ज्ञातव्यं चेत् वाक्ये क्रियायाः महत्त्वं ज्ञातव्यम्। वाक्यं यद्भवति तस्य किं लक्षणम् इति चेत् न्यायदर्शनस्य व्याख्याकारः भवति वात्स्यायनः। सः वाक्यस्य एवं लक्षणं वदति। पदसमूहो वाक्यम् अर्थपरिसमाप्तौ। पदानां यः समूहः भवति सः समूहः वाक्यं भवति। कदा तद् वाक्यं भवति इति चेत् अर्थसमाप्तौ, नाम अर्थस्य यदा सम्पूर्तिः भवति। यस्य पदसङ्घातस्य श्रवणात् परं श्रोतुः अन्या कापि आकाङ्क्षा अवशिष्टा न भवति, तादृशः पदसङ्घातः वाक्यम् इत्युच्यते। अन्यदेकं लक्षणं भर्तृहरिणा वाक्यपदीये उच्यते। वाक्यस्य लक्षणं
साकांक्षावयवं भेदे परानाकांक्ष शब्दकं क्रियाप्रधानं गुणवद् एकार्थं वाक्यमुच्यते। अस्याः कारिकायाः सामान्यतः अयमर्थः पदसंघाते विद्यमानानां शब्दानां यदा परस्परं विच्छेदः क्रियते तदा तानि पदानि परस्परं आकांक्षायुक्तानि भवन्ति। साकांक्षावयवं भेदे भेदे सति तानि पदानि परस्परं साकांक्षाणि भवन्ति। परानाकांक्ष शब्दकं किन्तु यदा संघातरूपेण तेषां योजनं क्रियते तदानीं तु तादृशी आकांक्षा न भवति, आकांक्षा शान्ता भवति। क्रियाप्रधानं गुणवत् किञ्च यस्मिन् पदसंघाते क्रियारूपस्यार्थस्य प्राधान्यं वर्तते, किञ्च यस्मिन् पदसंघाते क्रियारूपस्य अर्थस्य वाचकः यः शब्दः तस्य शब्दस्य विशेषणभूताः ये शब्दाः भवन्ति ईदृशाणां शब्दानां संघातः वाक्यम् इत्युच्यते। एतावता वाक्यस्य लक्षणम् अस्माभिः ज्ञातं चेत् वाक्ये क्रियायाः प्राधान्यं ज्ञातम् अस्माभिः। अतएव महाभाष्यकारः अर्थवत् सूत्रभाष्ये वदति दशदाडिमानि षडपौपाः कुण्डमजाजिनम् इत्यादि शब्दाः अस्माभिः प्रयुज्यन्ते। तदानीं दशदाडिमानि इत्युक्ते किम्? अस्माकम् आकांक्षा शान्ता न भवति। दशदाडिमानि क्रेतव्यानि वा, दशदाडिमानि पक्वानि वा, दशदाडिमानि सुरक्तानि दृश्यन्ते वा, दशदाडिमानि इति शब्दप्रयोगात् वक्तुः किं विवक्षितम्? एवं या आकांक्षा श्रोतुः वर्तते सा आकांक्षा शान्ता न भवति। अतः पदसंघातः सह वाक्यं भवति यस्मिन् पदसंघाते क्रियापदं भवति। क्रियापदस्य श्रवणात् परमेव श्रोतुः आकांक्षा शान्ता भवति। इदानीं क्रियावाचकं पदं पदसंघाते अस्ति तर्हि तस्याः क्रियायाः कारकाणि यानि भवन्ति, कारकाणि यानि भवन्ति नाम क्रियां जनयन्ति तानि कारकाणि भवन्ति। यतो हि पदसंघातरूपे वाक्ये क्रियारूपस्यार्थस्य प्राधान्यं वर्तते, स च क्रियारूपः अर्थः धातुना उच्यते। धातोः अर्थद्वयम् उक्तं वैयाकरणैः, फलं व्यापारश्च। तत्रापि व्यापारः प्रधानः, यतो हि फलं व्यापारादेव जायते, अतः व्यापारः प्रधानः वर्तते। एवञ्च व्यापारस्य जनकानि यानि तत्त्वानि भवन्ति तानि कारकाणि भवन्ति। अतएव कारकाणां तथा महत्त्वं वर्तते। कथम् इति चेत् पदसंघातः वाक्यं भवति, पदसंघातः तदा एव पूर्णः भवति यदा तत्र तिङन्तं किमपि पदं प्रयुज्यते। तिङन्ते पदे अपि धातोः अर्थः क्रियारूपः यः अर्थः वर्तते सः प्रधानः भवति। तस्याः क्रियायाः निर्वर्तकानि यानि तत्त्वानि भवन्ति तानि कारकाणि भवन्ति इति कृत्वा कारकाणां महत्त्वं वर्तते तमाम्। अतएव भाष्यकारः कारके इति सूत्रभाष्ये कारकशब्दस्य लक्षणमेवम् अवादीत्। करोति क्रियां निर्वर्तयति इति कारकम्। करोति, करोति नाम कारकं। किं करोति? क्रियां निर्वर्तयति। निर्वर्तयति नाम क्रियां निष्पादयति। क्रियां निष्पादयति नाम क्रियां जनयति। एवञ्च यद् तत्त्वं क्रियां जनयति तद् कारकं भवति।
अतः वैयाकरणैः नागेशप्रभृतिभिः कारकस्य लक्षणमेवमुच्यते क्रियाजनकत्वं कारकत्वम्। अयञ्च अर्थः सुसङ्गतः यतो हि कारकशब्दः यः वर्तते तत्र कृ धातोः णुवुल् प्रत्ययः कर्तृर्थे जातः अस्ति। अतः कारकं नाम क्रियाजनकम् इत्यर्थः। कारकं क्रियाजनकम्। भट्टोजी दीक्षित प्रभृतीनाम् इदं मतं वर्तते यत् कारकं नाम क्रियान्वयित्वं कारकत्वम्। येषाम् अर्थानां क्रियायाम् अन्वयः भवति तानि कारकाणि भवन्ति। भवतु यत्किंचिद् वा मतं भवतु, दीक्षितादीनां वा मतं भवतु, नागेशादीनां वा मतं भवतु, अस्माकं तु परमं मतं भवति भाष्यकारमतं प्रामाणिकं। भाष्यकारस्तु साक्षादेव माह करोति क्रियां निर्वर्तयति इति कारकम्। एतावता कारकशब्दार्थः अस्माभिः ज्ञातः। कारकं के निर्वर्तयन्ति इति प्रश्नः इदानीं जायते। कानि तत्त्वानि कारकं निर्वर्तयन्ति? क्रियां निर्वर्तयन्ति इति चेत् क्रियां निर्वर्तयति शक्तिः। शक्तिः या भवति सा क्रियां निर्वर्तयति। शक्तिः क्रियां निर्वर्तयति चेत् शक्तिः कारकं वा शक्तिमत् कारकं वा इति संदेहो जायते। इदानीं रामेण बाणेन हतो बाली इति प्रसिद्धम् उदाहरणम् उच्यते। कर्तृकरणयोस्तृतीया इति सूत्रस्य प्रसिद्धम् उदाहरणम् उच्यते रामेण बाणेन हतो बाली। अत्र रामः कर्तृकारकं वर्तते। तर्हि इदानीम् अत्र प्रश्नः जायते, रामः कारकं वा रामे विद्यमाना शक्तिः कारकं वा इति प्रश्नः जायते। तदानीं वैयाकरणैः उच्यते शक्तिशक्तिमतोः अभेदव्यवहारात् शक्तिमतः अपि शक्तित्वेन नाम कारकत्वेन व्यवहारः भवति। यद्यपि रामे विद्यमाना या शक्तिः तया शक्त्या हननक्रिया संपादिता बालेः, तथापि लोके शक्तेः एवं शक्तिमतः अभेदव्यवहारः अस्ति। अभेदव्यवहारस्य बहूनि कारणानि भवन्ति। एवञ्च शक्तिशक्तिमतोः अभेदव्यवहारात् शक्तिमतः अपि शक्तित्वेन व्यवहारः कर्तुं शक्यते इति कृत्वा शक्तिमतः अपि कारकत्वेन ग्रहणं वर्तते। एवञ्च कारकत्वं नाम क्रियाजनकत्वशक्तिः। एतावता कारकशब्दस्य अर्थः अस्माभिः सुष्ठु चिन्तितः इति मन्ये। इदानीं सप्तविभक्तयः सन्ति। कारकाणि सन्ति षट्। कानि तानि इति चेत् कर्ता कर्म च करणं च संप्रदानं तथैव च अपादानं चाधिकरणम् इत्याहुः कारकाणि षट्। षट् कारकाणि सन्ति। कर्तृकारकं, कर्मकारकं, करणकारकं, संप्रदानकारकं, अपादानकारकं, अधिकरणकारकं। कारकाणि सन्ति षट्, विभक्तयः सन्ति सप्त। एतावता अस्माभिः ज्ञातं कारकं नाम क्रियाजनकत्वशक्तिः। सा च शक्तिः बहुविधा वर्तते। कर्तृरूपा वर्तते, कर्मरूपा वर्तते, करणरूपा वर्तते, संप्रदानरूपा वर्तते, अपादानरूपा वर्तते, एवं अधिकरणरूपा वर्तते। नाम शक्तेः एते सर्वे प्रकाराः सन्ति। एकैकस्य प्रकारस्य बोधनार्थम् एकैका विभक्तिः भवति। एवञ्च कारकरूपः अर्थः यदि विवक्षितः तदानीं विभक्तिप्रत्ययः अवश्यं विधेयः। अयं सम्बन्धः कारकाणां विभक्तिप्रत्ययानां च वर्तते। किन्तु अत्र इदानीं समस्या का अस्ति इति चेत्
कारकाणि सन्ति षट्, विभक्तयः सन्ति सप्त। कथम् इति चेत् पश्यामः। सप्त विभक्तयः सन्ति खलु। प्रथमा विभक्तिः, द्वितीया विभक्तिः, तृतीया विभक्तिः, चतुर्थी विभक्तिः, पंचमी विभक्तिः, षष्ठी विभक्तिः, सप्तमी विभक्तिः। प्रथमा विभक्तेरेव भेदः वर्तते संबोधन विभक्तिरिति। भवतु एतावता सप्त विभक्तयः सन्ति। तत्र षष्ठी विभक्तिः या वर्तते, षष्ठ्याः कारकत्वं नास्ति। अस्माभिः इदानीमेव चिन्तितं कारकं नाम क्रियाजनकम्। षष्ठी विभक्तिः संबंधार्थे भवति। षष्ठी विभक्तिः कस्मिन् अर्थे भवति? संबंधार्थे भवति। संबंधः कदापि क्रियां न जनयति भोः। रामस्य गृहं पश्यति, देवदत्तः रामस्य गृहं पश्यति। दर्शनकर्मीभूतं वर्तते गृहं, द्रष्टा वर्तते देवदत्तः। गृहं राम संबंधी वर्तते, रामं तु न पश्यति देवदत्तः। अस्माभिः कारकस्य किं लक्षणम् इदानीं चिन्तितं? कारकं नाम क्रियाजनकम्। संबंधः कदापि क्रियां न जनयति। देवदत्तः यज्ञदत्तस्य गृहं पश्यति। यज्ञदत्तस्य गृहं पश्यति, न तु यज्ञदत्तं। नाम यज्ञदत्त संबंधी गृहं पश्यति इत्यर्थः। एवञ्च यज्ञदत्तस्य दर्शनक्रियायां जनकत्वं किमपि नास्ति। दर्शनक्रियायाः जनकत्वे यज्ञदत्तस्य निमित्तत्वं किमपि नास्ति। अतः षष्ठ्याः कारकत्वं नास्ति। एतावता सप्तसु विभक्तिषु एका विभक्तिः गता। का विभक्तिः? षष्ठी विभक्तिः। कति विभक्तयः अवशिष्टाः इदानीं? षट् विभक्तयः। कारकाणि कति अवशिष्टानि सन्ति? षट् कारकाणि अवशिष्टानि सन्ति। इदानीं का विभक्तिः कस्मिन् अर्थे भवति? कीदृशं कारकशक्तिरूपम् अर्थं का विभक्तिः कथयति इत्यमुं विषयम् इदानीं स्पष्टं वयं जानीमः। आदौ द्वितीयां विभक्तिं स्वीकुर्मः, तृतीयां विभक्तिं स्वीकुर्मः, सप्तमी विभक्तिं स्वीकुर्मः। ततः पूर्वं प्रश्नः जायते, प्रथमा विभक्तिः किमर्थं न स्वीकृता? भवतां प्रश्नः स्यात्, भोः भवता इदानीमेव उक्तं षट् कारकाणि सन्ति, षट् विभक्तयः कारकार्थ बोधिकाः। षष्ठ्यास्तु कारकत्वं नास्ति एव। तर्हि प्रथमा विभक्तेः अर्थम् आदौ उक्त्वा भवता अग्रे गन्तव्यम्। प्रथमा विभक्तिः कस्मिन् अर्थे प्रवर्तते इति चेत् उच्यते प्रातिपदिकार्थमात्रे प्रथमा भवति। सामान्यतः संस्कृतभाषां शिक्षितुं ये आरभन्ते तेषां सामान्यतः इदं चिन्तनं भवति, किं कर्तृकारक प्रथमा विभक्तिः कर्तृकारकं कर्तृकारकरूपः अर्थः विवक्षितश्चेत् प्रथमा विभक्तिः। किन्तु एवं नास्ति। प्रथमा विभक्ति कर्तरि प्रथमा विभक्तिः न भवति भोः, कर्तरि तृतीया विभक्तिः भवति। प्रथमा विभक्तिस्तु प्रातिपदिकार्थमात्रे भवति। एवञ्च प्रथमा विभक्तिः प्रातिपदिकार्थमात्रे भवति। को नाम प्रातिपदिकार्थः इति इदानीं भवतां प्रश्नः स्यात्। एतावता चित्रं किञ्चित् स्पष्टं करोमि। भवतां बुद्धौ किमपि चित्रं निर्मितं स्यात् इदानीं, तच्चित्रं किञ्चित् स्पष्टीकृत्य अग्रे गच्छामि। षट् कारकाणि सन्ति। कारकं नाम क्रियाजनकं, क्रियाजनकं नाम क्रियाजनकत्वशक्तिः। शक्तेः कारकत्वं वक्तव्यं, तथापि शक्तिशक्तिमतोः अभेदव्यवहारात् शक्तिमतः अपि कारकत्वेन व्यवहारः भवति। एतावता षट् कारकाणि सन्ति, सप्त विभक्तयः सन्ति।
सप्तसु विभक्तिषु षष्ठ्याः कारकत्वं नास्ति, अतः षष्ठीं विभक्तिं पार्श्वे स्थापयामः। अवशिष्टाः इदानीं षड् विभक्तयः, षड् विभक्ति प्रत्ययाः, षड् विभक्ति प्रत्ययाः षट् कारकाः। तत्र प्रथमा विभक्तिः कर्तरि न भवति, इदं बुद्धौ स्थापयामः वयम्। प्रथमा विभक्तिः प्रातिपदिकार्थमात्रे भवति। भोः, प्रातिपदिकार्थो नाम कः इति चेत् उच्यते नियतोपस्थितिकः प्रातिपदिकार्थः। किं नियतोपस्थितिकः प्रातिपदिकार्थः इत्यस्य कोऽर्थः इति चेत् उच्यते यस्मिन् शब्दे उच्चारिते सति यः अर्थः नियततया बुद्धौ भासते स एव अर्थः प्रातिपदिकार्थः। यस्मिन् शब्दे उच्चारिते यः अर्थः नियततया बुद्धौ भासते सः अर्थः एव प्रातिपदिकार्थः। तस्मिन्नेव अर्थे प्रथमा विभक्तिः भवति। नाम सामान्य विभक्ति प्रत्ययः प्रथमा विभक्तिः इति वक्तव्यम्। इतोपि सरलया रीत्या बोधयामश्चेत् एवं वक्तुं शक्नुमः। किम्? आङ्ग्लभाषायाम् इस् इति शब्दः यः वर्तते, इस् IS, सः क्रियापदप्रयोगे अपि प्रयुज्यते, एवं संज्ञाशब्दात् पूर्वमपि प्रयुज्यते। एकम् उदाहरणं वदामि। देवदत्ता इज गोइंग, अत्र इज इति यः शब्दः अस्ति सः तु क्रिया विषये वर्तते, तं विषयं त्यजामः। दिस इज बुक, दिस इज गुड, दिस इज कार, दिस इज हाउस। अत्र सर्वत्रापि संज्ञा शब्देभ्यः पूर्वम् इज इति शब्दः प्रयुज्यते। तस्मिन् अर्थे प्रथमा विभक्तिः भवति इति वक्तुं शक्यते। एतावता प्रथमा विभक्तिः गता। गता नाम सः अर्थः अस्माभिर्ज्ञातः। प्रथमा विभक्तिः प्रातिपदिकार्थे भवति। अन्येपि अर्थाः उक्ताः सन्ति। प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा। प्रथमा विभक्तिः प्रातिपदिकार्थ मात्रे भवति, एवं लिंग मात्राद्याधिक्ये अपि भवति। प्रातिपदिकार्थ मात्रे प्रथमा। उदाहरणानि एवं उक्तानि सन्ति। उच्चैः नीचैः कृष्णः श्रीः ज्ञानम्, एतानि उदाहरणानि ग्रन्थेषु उक्तानि सन्ति, कौमुद्यादिषु। सामान्यतः अस्माभिरपि सर्वेपि शब्दाः स्वीकर्तुं शक्यन्ते। संज्ञावाचक शब्दाः पुस्तकं, गृहं, वस्त्रं, पटः, लेखनी, सर्वत्रापि प्रातिपदिकार्थः वर्तते। एवञ्च प्रातिपदिकार्थः नाम यस्मिन् शब्दे उच्चारिते सति यः अर्थः नियततया बुद्धौ भासते स एव अर्थः प्रातिपदिकार्थः। तस्मिन्नेव अर्थे प्रथमा विभक्ति। एवञ्च सामान्य विभक्ति प्रत्ययः कः इति चेत् प्रथमा विभक्ति प्रत्ययः। यस्मिन् सन्दर्भे अस्माभिः आङ्ग्लभाषायां संज्ञावाचक शब्दात् पूर्वम् इस् इति शब्दः प्रयुज्यते, तस्मिन्नेव सन्दर्भे संस्कृतभाषायां प्रथमा विभक्तिः भवति इति सामान्यतः कथनं, न तु शास्त्रीयरीत्या। शास्त्रीयरीत्या तु इदमेव कथनं, नियतोपस्थितिकः प्रातिपदिकार्थः इति। एतावता प्रथमा विभक्तिः कस्मिन् अर्थे भवति इति अस्माभिः ज्ञातं। षट् कारकाणि सन्ति। तेषु कारकेषु प्रथमा विभक्तिः कस्मिन्नपि कारकविशेषे न भवति, प्रातिपदिकार्थमात्रे भवति। अतः प्रथमां विभक्तिमपि पार्श्वे स्थापयामः। एतावता कति विभक्तयः अवशिष्टाः? 5। षष्ठी विभक्तिस्तु पूर्वमेव गता। प्रथमा विभक्तिरपि प्रातिपदिकार्थमात्रं बोधयति, न तु कारकरूपं विशिष्टमर्थम्। एतावता प्रथमा विभक्तिरपि गता। कति विभक्तयः इदानीम् अवशिष्टाः? 5। द्वितीया विभक्तिः, तृतीया विभक्तिः, चतुर्थी विभक्तिः,
पंचमी विभक्ति एवं सप्तमी विभक्ति इति पंच विभक्ति प्रत्ययाः इदानीम् अवशिष्टाः। एतेषु पंचसु विभक्ति प्रत्ययेषु द्वितीया विभक्तिः, तृतीया विभक्तिः एवं सप्तमी विभक्तिः, एतासां तिसृणां विभक्तीनाम् आधारः इत्यर्थः वर्तते। आधारः नाम आश्रयः इत्यर्थः वर्तते। आश्रयः इत्युक्ते आश्रयतावान् इत्यर्थः शास्त्रीयरीत्या वक्तव्यं चेत्। भोः आश्रयता इत्युक्तम्, आश्रयतावान् इत्युक्तम्, आश्रयः इत्युक्ते कस्य आश्रयः नाम द्वितीया विभक्तिः वर्तते, तृतीया विभक्तिः वर्तते एवं सप्तमी विभक्तिः वर्तते। एतासां तिसृणां विभक्तीनाम् आश्रयः इत्यर्थः उक्तः। आश्रयः इत्युक्ते आधारः। आश्रयः इत्यर्थः उक्तः। कस्य इमाः तिस्रः विभक्तयः आश्रयाः सन्ति अथवा कस्यार्थस्य प्रतिपादनम् इमाः तिस्रः विभक्तयः कुर्वन्ति आश्रयरूपस्य कस्यार्थस्य इति चेत् कारके इति अधिकारसूत्रं सर्वत्रापि कारकप्रकरणे वर्तते, अधिकृतम् अस्ति। सर्वत्रापि कारकप्रकरणे सूत्रेषु इदं सूत्रम् अन्वेति। कारकं नाम क्रियाजनकम्। एवञ्च प्रत्यासत्य क्रियायाः यः आश्रयः वर्तते सः आश्रयरूपः अर्थः। एवं प्रत्यासत्य क्रियावाचकः यः धातुः तस्य यदर्थद्वयम्। क्रियावाचकः यः धातुः तस्य अर्थद्वयम् उच्यते। फलव्यापारयोर्धातुः वैयाकरणभूषणसारादिषु उद्ग्रन्थेषु धात्वर्थः एवं निरूप्यते। कथम् इति चेत् फलव्यापारयोर्धातुराश्रयेतु तिङः स्मृताः। फलव्यापारयोर्धातुः धातोः अर्थद्वयं वर्तते, फलं व्यापारश्च। एवञ्च आश्रयः इत्युक्ते कस्य आश्रयः इति जिज्ञासायां प्रत्यासत्तिन्यायेन अस्माभिः इदं ज्ञायते। अथवा प्रकरणवशात् कारकप्रकरणं वर्तते। कारकं नाम क्रियाजनकम्। वाक्ये च क्रियावाचकः धातुः वर्तते, धातोश्च अर्थद्वयम् उक्तम्, फलं व्यापारश्च। एवञ्च आश्रयः इत्युक्ते कस्य आश्रयः इति चेत् व्यापारस्य आश्रयः, फलस्य आश्रयः, कर्तृकर्मद्वारा क्रियायाः आश्रयः। एतावता त्रयः आश्रयरूपाः अर्थाः अस्माभिर्ज्ञाताः। त्रयः आश्रयरूपाः अर्थाः कथं पश्यन्तु। धातोः अर्थद्वयं वर्तते, फलं व्यापारश्च। व्यापारस्याश्रयः कर्ता भवति, फलस्याश्रयः कर्म भवति। कर्तृकर्मद्वारा क्रियायाः आश्रयः अधिकरणं भवति। कानि सूत्राणि सन्ति इति पश्यामः इदानीम्। आदौ कर्मकारकं पश्यामः। यतोहि प्रथमा विभक्तिस्तु गता, प्रातिपदिकार्थमात्रे प्रथमा भवति, लिङ्गाद्याधिक्ये प्रथमा विभक्तिः भवति। तां विभक्तिं पार्श्वे स्थापयामः। इदानीं क्रमः वर्तते द्वितीया विभक्तेः। द्वितीया विभक्तेः अर्थः कर्तुरीप्सिततमं कर्म इति सूत्रार्थेन उच्यते। नाम कर्तुरीप्सिततमं कर्म इति सूत्रार्थः, इति सूत्रस्य अर्थः ज्ञायते चेत् द्वितीया कर्मणि भवति, कर्म कीदृशं भवति इति ज्ञायते। कर्तुरीप्सिततमं कर्म इति सूत्रम्। अनेन सूत्रेण कर्मसंज्ञा विधीयते।
क्रियाजन्य फलाश्रयः कर्म इति वदामः। क्रियाजन्य फलाश्रयः धातोः अर्थद्वयं वर्तते। फलं व्यापारश्च, व्यापारः नाम क्रिया, क्रियया यद् जन्यं भवति, क्रियया यन् निष्पन्नं भवति फलं, तस्य फलस्य आश्रयः भवति कर्म। इदानीं भवतां प्रश्नः स्यात्, भवता उक्तं कारकं नाम क्रियाजनकत्वं, क्रियाजनकत्वं नाम शक्तिः, तर्हि क्रियाजन्य फलाश्रयः शक्तिः भवति वा इति प्रश्नः जायते। इदानीं क्रियाजन्य फलस्य आश्रयः यः वर्तते सः आश्रयः शक्तिः भवति वा इति चेत् अस्माभिः उच्यते अत्र शक्तिः नाम ऊर्जारूपा शक्तिः इति न, क्रियाया वर्तते तस्याः क्रियायाः निर्वृत्तौ यानि यानि साधनानि भवन्ति तानि सर्वाणि साधनानि कारकाणि इत्युच्यन्ते। अतः कर्मरूपेण स्थित्वा किमपि साधनं पाकरूपां क्रियां निर्वर्तयति चेत् तद् साधनम् अपि कारकं वर्तते। भवद्भिः किञ्चित् अवगतम् इति मन्ये, किञ्चित् किं सर्वात्मना अवगतं स्यात् इति मन्ये। अवगतं चेत् अग्रे गच्छामि। नाम सर्वाणि कारकाणि क्रियां निर्वर्तयन्ति, क्रियां जनयन्ति। एकैकस्य कारकस्य क्रियाजननत्व सामर्थ्यं भिन्नं भिन्नं वर्तते, किन्तु सर्वाण्यपि भिन्नानि सामर्थ्यानि सामर्थ्यमेव, तत् सामर्थ्यमेव कारकम् इत्युच्यते। कथम् इति एकम् उदाहरणं वदामि। कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मसंज्ञा विधीयते। कस्य कर्मसंज्ञा विधीयते इति चेत् क्रियया यत् फलं जायते तस्य फलस्य यः आश्रयः तस्य आश्रयस्य कर्मसंज्ञा विधीयते। चैत्रः ग्रामं गच्छति, देवदत्तः तण्डुलं पचति, एवं प्रसिद्धानि उदाहरणानि सन्ति। कर्तुरीप्सिततमं कर्म इति सूत्रेण तण्डुलस्य कर्मसंज्ञा जाता। चैत्रः तण्डुलं पचति इति पश्यामः। चैत्रः तण्डुलं पचति इत्यत्र तण्डुलः कर्म वर्तते। कथं कर्म वर्तते इति वदामि। आचार्याः अत्र समयः कियान् वर्तते व्याख्यानस्य? 12 ओहो, तर्हि संक्षेपेण करणीयं स्यात् मया। अस्तु, तर्हि इदानीं क्रियाजन्य फलाश्रयः कर्म इत्युक्ते चैत्रस्तण्डुलं पचति इत्यत्र पश्यामः। चैत्रः तण्डुलं पचति इत्यत्र पचति इति तिङन्तं प्रधानं वर्तते वाक्ये, यतो हि पदसमूहः वाक्यम् अर्थसमाप्तौ इत्युक्तम् अस्माभिः। पदसमूहः वाक्यं भवति चेत् तस्मिन् वाक्ये प्रधानं भवति तिङन्तं। तत्रापि व्यापाररूपः अर्थः प्रधानः। व्यापाररूपम् अर्थं कथयति धातुः। तर्हि पचति इत्यत्र धातुः वर्तते पच धातुः। पच धातोः अर्थद्वयं वर्तते। व्यापारः फलं। कीदृशः व्यापारः अत्र पच धातोः वर्तते इति चेत् विक्लित्यनुकूलव्यापारः अर्थः वर्तते। पच धातोः व्यापाररूपः अर्थः। फलरूपः अर्थः वर्तते विक्लित्ति। इदानीं फलरूपः यः अर्थः वर्तते विक्लित्तिरूपः अर्थः, तस्याः विक्लित्तेः आश्रयः भवति तण्डुलः। व्यापारस्य आश्रयः भवति देवदत्तः, फलस्य आश्रयः भवति तण्डुलः। अतः कर्मणः अन्यदपि लक्षणम् उक्तम्।
नागेशादिभिः कर्त्रा स्वनिष्ठ व्यापार प्रयोज्य फलेन संबन्धुमिष्यमाणम् नाम कर्ता यं व्यापारं करोति तस्य व्यापारस्य यत् फलं तेन फलेन यं सम्बन्धुमिच्छति तस्य कर्मसंज्ञा भवति। उदाहरणं पश्यन्तु। चैत्रः तण्डुलं पचति, पचति नाम विक्लित्यनुकूल व्यापारं करोति। विक्लित्तिः नाम मृदुत्वं। तण्डुलाः कठिनाः भवन्ति, तत्र विक्लित्तिः कोमलत्वं यथा जायेत तदनुकूलं व्यापारं करोति। विक्लित्यनुकूल व्यापारस्य यत् फलं, किं फलं? विक्लित्तिः। तेन फलेन कं सम्बन्धुमिच्छति देवदत्तः? तण्डुलं। विक्लित्ति रूपं फलं केन सह सम्बन्धुमिच्छति देवदत्तः? तण्डुलेन सह। अतः तण्डुलः विक्लित्ति रूप फलस्य आश्रयः वर्तते। तस्य आश्रयस्य कर्मसंज्ञा कर्मणि द्वितीया विभक्तिः भवति। अतः चैत्रः तण्डुलं पचति इत्यत्र तण्डुलस्य कर्मसंज्ञा कर्मणि द्वितीया। एतावता द्वितीया विभक्तिः अस्माभिः ज्ञाता। इदानीं तृतीयां विभक्तिं प्रत्यागच्छामः। एवञ्च द्वितीया विभक्तेः आश्रयः इत्यर्थः वर्तते। किं रूपः आश्रयः? कस्य क्षन्तव्यः, कस्य आश्रयः इति चेत् फलस्य आश्रयः। धात्वर्थ व्यापारजन्य फलाश्रयः। धातोः यः अर्थः वर्तते व्यापारः, तज्जन्यं यत् फलं तस्य यः आश्रयः सः आश्रयः भवति कर्म, कर्मणि द्वितीया विभक्ति। अतः चैत्रस्तण्डुलं पचति इत्यत्र तण्डुलस्य कर्मसंज्ञा कर्मणि द्वितीया विभक्ति। इदानीं तृतीया विभक्ति। एवञ्च द्वितीया विभक्तेरपि आश्रयः इत्यर्थः, तृतीया विभक्तेरपि आश्रयः इत्यर्थः। किन्तु द्वितीया विभक्तेः आश्रयरूपः अर्थः किं रूपः? कस्य आश्रयः इति चेत् फलस्य। इदानीं तृतीया विभक्तेरपि आश्रयः इत्यर्थः वर्तते, किन्तु फलाश्रयः इति न, व्यापाराश्रयः। व्यापाराश्रयः। एवञ्च कर्तरि तृतीया विभक्तिः भवति। कर्तरि का विभक्तिः भवति? तृतीया विभक्तिः भवति। कर्ता व्यापाराश्रयः। स्वतन्त्रः कर्ता। स्वतन्त्रः कर्ता इत्युच्यते अस्माभिः। आश्रयमात्रम् इत्यर्थः उच्यते। कस्य आश्रयः इति चेत् व्यापाराश्रयः। व्यापाररूपः अर्थः धातुना प्रतिपाद्यते। अतः व्यापाररूपः अर्थः कर्तुः भवितुं नार्हति, किन्तु व्यापाररूपस्य अर्थस्य आश्रयभूतः यः वर्तते सः भवति कर्ता। कर्तरि तृतीया विभक्तिः भवति, कर्तृकरणयोस्तृतीया इति सूत्रेण। एवमेव कर्तरि यथा तृतीया विभक्तिः भवति तद्वदेव करणेऽपि तृतीया विभक्तिः भवति। कर्तृकरणयोस्तृतीया इत्येव सूत्रम्। कर्तृसंज्ञा विधायकं सूत्रं वर्तते स्वतन्त्रः कर्ता। करणसंज्ञा विधायकं सूत्रं वर्तते साधकतमं करणम्। कर्तरि करणे च तृतीया विभक्ति विधायकं सूत्रं भवति कर्तृकरणयोस्तृतीया। करणम् इत्युक्ते किं तद् अग्रे वदिष्यामि। एतावता कर्ता वर्तते व्यापाराश्रयः। फलाश्रयः भवति कर्म, कर्मणि द्वितीया विभक्तिः। व्यापाराश्रयः भवति कर्ता, कर्तरि तृतीया विभक्तिः। कर्तरि प्रथमा विभक्तिः न भवति, प्रातिपदिकार्थमात्रे प्रथमा विभक्तिः भवति। कर्तरि प्रथमा विभक्तिस्तु अनुक्ते कर्तरि तृतीया विभक्तिः भवति, उक्ते कर्तरि तु प्रातिपदिकार्थमात्रे प्रथमा भवति। एतावता कर्तरि तृतीया विभक्तिः भवति, करणेऽपि तृतीया विभक्तिः। अस्य प्रसिद्धम् उदाहरणम् उच्यते रामेण बाणेन हतो बाली। रामेण बाणेन हतो बाली इत्यत्र रामः कर्ता वर्तते, बाणः करणं वर्तते। एवञ्च रामस्य कर्तृत्वात् कर्तरि तृतीया विभक्तिः, बाणस्य करणत्वात् करणे तृतीया विभक्तिः।
रामस्य कर्तृसंज्ञा स्वतन्त्रः कर्ता इति सूत्रेण, बाणस्य करणसंज्ञा साधकतमं करणम् इति सूत्रेण। किन्तु तृतीया विभक्ति विधायकं सूत्रं तु एकमेव, कर्तृकरणयोस्तृतीया। इदानीं रामेण बाणेन हतो बाली इति वाक्यस्य श्रवणात् परं कथमर्थबोधः भवति अस्माकम् इति चेत्, रामकर्तृका बाणकरणक प्राणवियोगाश्रयो वाली इत्यर्थः अस्माभिः ज्ञायते। रामकर्तृका बाणकरणक प्राणवियोगाश्रयो वाली इत्यर्थः अस्माभिः ज्ञायते। रामः कर्ता वर्तते, कर्तृरूपः अर्थः स्पष्टः, व्यापाराश्रयः वर्तते। व्यापारः कः वर्तते अत्र इति चेत् अस्माभिः धातुः द्रष्टव्यः। रामेण बाणेन हतो बाली इत्यत्र हतः इति शब्दः वर्तते। अस्मिन् शब्दे हन धातुः अस्ति। हन धातोः प्राणवियोगानुकूलव्यापारः इत्यर्थः वर्तते। प्राणवियोगानुकूलव्यापारः, प्राणवियोगानुकूलव्यापारं कः करोति? बालिनः प्राणाः गच्छेयुः इत्येतदर्थं तदनुकूलव्यापारं, तदनुकूलव्यापारं नाम प्राणवियोगानुकूलव्यापारं कः करोति? रामः। एवञ्च प्राणवियोगानुकूलव्यापारस्य आश्रयः भवति रामः इति कृत्वा व्यापाराश्रयस्य कर्तृसंज्ञा भवति इति कृत्वा कर्तरि तृतीया विभक्तिः जाता अस्ति रामेण। इदानीम् अवशिष्टः बाणशब्दः। बाणशब्दस्य तु करणसंज्ञा वर्तते, तत्र करणे तृतीया वर्तते, न तु कर्तरि तृतीया। किं नाम करणम् इति चेत् साधकतमं करणम् इति सूत्रेण क्रियासिद्धौ प्रकृष्टोपकारकस्य कारकस्य करणसंज्ञा विधि। सूत्रं वर्तते साधकतमं करणम्। साधकतमं करणं सूत्रस्य अर्थः एवम् उच्यते। क्रियासिद्धौ, क्रियासिद्धौ नाम क्रियानिष्पत्तौ, क्रियायाः अभिनिर्वृत्तौ प्रकृष्टोपकारकं यत् कारकं तत् करणसंज्ञं भवति। इदानीम् अस्माकं प्रश्नः भवति, कर्ता प्रकृष्टः उपकारकः अस्ति खलु क्रियायाः। क्रियासिद्धौ प्रकृष्टः उपकारकः कर्ता भवति, तर्हि करणं प्रकृष्टोपकारकम् इति कथम् उच्यते भवता इति प्रश्नः स्यात् अत्र। इति चेत् अत्र प्रकृष्टत्वम् अन्यादृशं विवक्षितम्। नाम साधकतमं करणम् इति सूत्रस्य अर्थः एवम् उच्यते, क्रियासिद्धौ प्रकृष्टोपकारकं कारकं करणसंज्ञं स्यादिति। तर्हि करणं प्रकृष्टोपकारकं भवति वा क्रियासिद्धौ, अथवा कर्ता क्रियासिद्धौ प्रकृष्टोपकारकः भवति वा इति अस्माकं मनसि प्रश्नः जायते। किन्तु अत्र तादृशं प्रकृष्टत्वं न विवक्षितम्। अत्र विवक्षितं प्रकृष्टत्वम् एवम् अस्ति, यद्व्यापाराव्यवधानेन क्रियानिष्पत्तिः तत्प्रकृष्टम्। अतः भर्तृहरिरपि वदति, क्रियायाः परिनिष्पत्तिर्यद्व्यापारादनन्तरं विवक्ष्यते यदा यत्र करणं तत् तदा स्मृतम् इति। अत्र क्रियासिद्धौ प्रकृष्टोपकारकं नाम रामेण बाणः त्यक्तः, वालिम् उद्दिश्य रामेण बाणः त्यक्तः। रामस्य व्यापारः वर्तते। कीदृशः व्यापारः? वालेः प्राणाः वियुक्ताः भवेयुः, तदर्थं प्राणवियोगानुकूलव्यापारः रामेण कृतः। सः व्यापाराश्रयः वर्तते, तस्य कर्तृसंज्ञा जाता। अनन्तरं बाणः वर्तते मध्ये। बाणः प्रकृष्टोपकारकः कथम् अस्ति, रामः कथं नास्ति इति चेत्, प्राणवियोगानुकूलव्यापारजन्यं यत् फलं, किं फलं? प्राणवियोगः। प्राणवियोगरूपं यत् फलं, तस्मात् अव्यवहितपूर्वं यत् साधनं भवति, यत् कारकं भवति, तद् प्रकृष्टं भवति। अत्र प्रकृष्टं नाम श्रेष्ठम् इति अर्थः न। प्रकृष्टं नाम यद् साधनं नाम यद् कारकं फलोत्पत्त्यव्यवहितपूर्वं भवति, तत्कारकं करणसंज्ञं भवति।
फलोत्पत्त्यव्यवहित पूर्वत्वमेवात्र प्रकृष्टत्वम् एवञ्च रामेण बाणः त्यक्तः चेदपि प्राणवियोग रूपं यत् फलं तस्मात् अव्यवहित पूर्वं बाणः वर्तते न तु रामः अतः बाणस्य कारणसंज्ञा वर्तते एतावता अस्माभिः करणकारकम् अपि ज्ञातं कर्तृकारकम् अपि ज्ञातं कर्तृकारके एवं करणकारके तृतीया विभक्तिः भवति कर्मणि द्वितीया विभक्तिः भवति कर्म इत्युक्ते फलाश्रयः कर्ता इत्युक्ते व्यापाराश्रयः करणम् इत्युक्ते क्रियासिद्धौ प्रकृष्टोपकारकं यत् कारकं तद् करणं भवति करणे एवं कर्तरि तृतीया विभक्तिः भवति अत्र प्रकृष्टत्वं नाम श्रेष्ठत्वं न अपितु फलनिष्पत्तेः अव्यवहित पूर्वत्वं प्रकृष्टत्वम् अत्र एतावता करणकारकम् अपि जातम् इदानीं सम्प्रदानकारकं प्रति गच्छामः संप्रदान संज्ञा विधायकं सूत्रं भवति कर्मणायमभिप्रैति ससंप्रदानम् कर्मणायमभिप्रैति ससंप्रदानम् क्रियया नाम कर्ता वर्तते कर्ता कर्म करणीकृत्य यम उद्दिशति सह उद्देश्य रूपः अर्थः संप्रदानम् इत्युच्यते संप्रदाने चतुर्थी विभक्तिः भवति अतः उद्देश्यः चतुर्थ्यर्थः इत्युच्यते उद्देश्यः नाम विप्राय गां ददाति इति उदाहरणं पश्यामः कर्मणायमभिप्रैति ससंप्रदानम् विप्राय गां ददाति इत्यत्र गौः वर्तते कर्म तत्कर्म साधनीकृत्य करणीकृत्य उद्देश्यभूतं करोति विप्रं नाम कश्चित् राजा वर्तते सः राजा विप्राय गां ददाति तत्र गोरूपं यत् कर्म वर्तते तत्कर्म साधनीकृत्य राजा उद्देश्यभूतं यं करोति सः उद्देश्य रूपः अर्थः संप्रदानं भवति संप्रदाने चतुर्थी विभक्तिः भवति नाम एवं उच्यते वैयाकरणैः यत्किंचित् धातुपात्त व्यापारजन्य फलाश्रय रूप कर्मणा संबंधुम अभिप्रेयमाणः अर्थः संप्रदानम् व्यापारजन्यं यत् फलं तस्य फलस्य यः आश्रयः फलस्य आश्रयः भवति कर्म तेन कर्मणा संबंधुम अभिप्रेयमाणः यः अर्थः भवति नाम फलेन संबंधुमिष्यमाणः भवति कर्म तस्य कर्मणः संबंधं येन सह कर्तुम् इच्छति तद्भवति संप्रदानम् अयं भेदः इदं च संप्रदानं त्रिविधं वर्तते अनिराकरण हेतुकं संप्रदानं प्रेरणा हेतुकं संप्रदानम् एवं अनुमति हेतुकं संप्रदानम् वाक्यपदीये उक्तमस्ति इदमेव सर्वं मनसि कृत्य अनिराकरणात् कर्तुस्त्यागाङ्गं कर्मणीप्सितं प्रेरणानुमतिभ्याञ्च लभते संप्रदानताम् इति अनिराकरण हेतुकं संप्रदानं नाम सूर्याय अर्घ्यं ददाति सूर्याय अर्घ्यं ददाति इत्यत्र अर्घ्यं कर्म वर्तते तत् कर्म देवदत्तः अर्घ्यस्य दाता वर्तते देवदत्तः कर्म वर्तते अर्घ्यं तम् अर्घ्यं येन सह संबंधुम् इच्छति केन सह सूर्येण सह उद्देश्य रूपेण नाम तस्य अर्घ्यस्य उद्देश्य भूतः कः वर्तते सूर्यः तस्य संप्रदान संज्ञा संप्रदाने चतुर्थी विभक्ति सूर्याय अर्घ्यं ददाति एवञ्च इदं संप्रदानम् अनिराकरण हेतुकं वर्तते अनिराकरण हेतुकं नाम सूर्याय अर्घ्यं ददाति देवदत्तश्चेत् सूर्यः न निराकरोति कदापि न वा अर्घ्यं दातुं वदति तादृशं यत् संप्रदानं भवति उद्देश्य रूपं तद् अनिराकरण हेतुकम् इत्युच्यते द्वितीयं संप्रदानं भवति प्रेरणा हेतुकं विप्राय गां ददाति
गोभ्यः धनं ददाति, गोभ्यः अन्नं ददाति, भृत्याय वेतनं ददाति। सर्वत्रापि आधुनिकानि उदाहरणान्यपि उच्यन्ते। भृत्याय वेतनं ददाति। अत्र भृत्याय वेतनं ददाति इति प्रेरणाहेतुकं नास्ति, किन्तु विप्राय गां ददाति इति तु प्रेरणाहेतुकं वर्तते। प्रेरणाहेतुकं किमस्ति? विप्रः राजानं प्रेरयति, भवान् मह्यं गां ददातु, एवं भवतः शुभं किमपि भविष्यति, अतः प्रेरयति। विप्रेण प्रेरितः सन् राजा विप्राय गां ददाति। अतः विप्रः यत् संप्रदानं वर्तते, विप्ररूपं यत् संप्रदानं तद् प्रेरणाहेतुकं संप्रदानं वर्तते। अनन्तरम् अनुमतिहेतुकं संप्रदानम्, उपाध्यायाय गां ददाति। उपाध्यायः शिष्यं न प्रेरयति, भो शिष्या मया विद्याध्यापिता, मह्यं गां देहि इति उपाध्यायः कदापि न वदति। यदि वदति चेत् सः उपाध्यायः न भवति कर्मणा। किन्तु शिष्यः स्वयमेव गुरुं प्रति श्रद्धया यदा गां दातुम् इच्छति गुरवे, तदानीं गुरुः अनुमतिं ददाति। गुरुणा अनुमतः शिष्यः, उपाध्यायेन अनुमतः शिष्यः उपाध्यायाय गां ददाति। एवञ्च अत्र उपाध्यायः अनुमतिहेतुकं सम्प्रदानं वर्तते। एवञ्च इदं सम्प्रदानं त्रिविधं भवति। अनन्तरम् आगच्छामः। प्रथमा विभक्तिः अस्माभिः ज्ञाता, प्रातिपदिकार्थमात्रे प्रथमा। द्वितीया विभक्तिः कर्मणि भवति। कर्म इत्युक्ते धात्वर्थ व्यापारजन्य फलाश्रयः कर्म, कर्मणि द्वितीया विभक्तिः। तृतीया विभक्तिः कर्तरि भवति, करणे भवति। व्यापाराश्रयः कर्ता भवति। करणं नाम यद्व्यापाराव्यवधानेन क्रियानिष्पत्तिः तत्करणं भवति, तत्कारकं करणं भवति। अनन्तरं सम्प्रदानकारकम्, उद्देश्यः चतुर्थ्यर्थः भवति। अनन्तरं पञ्चमी विभक्तिः कस्मिन् अर्थे भवति इति चेत्, पञ्चमी विभक्तिः अपादाने भवति। सूत्रं वर्तते ध्रुवमपाये अपादानम्। अपादाने पञ्चमी विभक्तिः भवति। एवं अपायः, अपायः नाम विश्लेषः, विश्लेषः नाम विभागः। विभागे अवधिभूतः यः अर्थः वर्तते स एव अर्थः पञ्चम्यर्थः भवति। अवधिः पञ्चम्यर्थः। एवञ्च विभागः यदा भवति तस्मिन् सन्दर्भे यस्मात् विभागः भवति, यस्मात् सः अवधिभूतः भवति, स एव अपादानं भवति। तस्मिन् अपादानरूपे कारके पञ्चमी विभक्तिः भवति। वृक्षात् पर्णं पतति, अश्वात् पतति, ग्रामात् आयाति, सर्वाणि उदाहरणानि एवं भूतानि सन्ति। अत्र सर्वत्रापि विभागः अस्ति। पश्यन्तु, वृक्षात् पर्णं पतति इत्यत्र पर्णं, पत्रं वृक्षात् पृथक् भवति। तस्मिन् पृथक् भावे अवधिभूतः यः वर्तते, यस्मात् पृथक् भवति पत्रं, कस्मात्? वृक्षात्। अतः वृक्षः अपादानं वर्तते। ये अपादान विभक्तेः अर्थः वर्तते अवधिः। अवधिः नाम यस्मात् विभागः भवति सः अवधिः भवति, तस्य अपादानसंज्ञा भवति। अपादाने पञ्चमी विभक्तिः भवति। इदमपि अपादानं त्रिविधमस्ति। निर्दिष्टविषयं किञ्चित्, उपात्तविषयं तथा, अनिर्दिष्टक्रियं चेति त्रिधापादानम् उच्यते। निर्दिष्टविषयम् इत्यस्य उदाहरणं वर्तते वृक्षात् पर्णं पतति, अश्वात् पतति इत्यादीनि उदाहरणानि सन्ति, ग्रामादायाति। उपात्तविषयस्य उदाहरणं भवति बलाहकात् विद्योतते विद्युत्। यत्र क्रियारूपः अर्थः केनापि धातुना नोच्यते, किन्तु अस्माभिः सः अर्थः स्वीक्रियते, उपादीयते, अतः अयम् उपात्तविषयः भवति। पुनः अनिर्दिष्टक्रियम् अपादानम् अपि भवति। नाम क्रियापदं न प्रयुज्यते, क्रियारूपः अर्थः न निर्दिश्यते। कुतो भवान् इति पृच्छन्ति। कुतो भवान् नाम भवान् कुतः आगतः इत्यर्थः, क्रियापदं न प्रयुक्तं। तादृशमपि अपादानं भवति।
अनन्तरं षष्ठी विभक्ति, षष्ठ्याः कारकत्वं नास्ति। इदानीं सप्तमीं प्रति गच्छामः। सप्तमी विभक्तेः अपि आधारः इत्यर्थः वर्तते। इदानीं प्रश्नः भवति, आधाररूपः अर्थः उक्तः खलु पूर्वमेव। व्यापारस्य आधारः भवति कर्ता, व्यापारजन्यफलस्य आधारः भवति कर्म, तर्हि पुनः आधारस्य अधिकरणसंज्ञा भवति इति कथम् उच्यते इति प्रश्ने सति उच्यते सत्यम्, आधारस्य यदा अधिकरणसंज्ञा प्राप्ता तस्याः अधिकरणसंज्ञायाः बाधः पराभ्यां कर्तृकर्मसंज्ञाभ्यां भवति। नाम आधारोऽधिकरणम् इति सूत्रं पूर्वं वर्तते, स्वतन्त्रः कर्ता इति सूत्रं परम् अस्ति, कर्तुरीप्सिततमं कर्म इति सूत्रं परम् अस्ति। पराभ्यां सूत्राभ्याम् अधिकरणसंज्ञायाः बाधा भविष्यति। तर्हि आधारस्य अधिकरणसंज्ञा कथं वा क्रियते, कर्तुं न शक्यते खलु इति जिज्ञासायाम् अस्माभिः उच्यते सत्यं, साक्षात् व्यापारस्य आधारः यः वर्तते तस्य कर्तृसंज्ञा, साक्षात् फलस्य यः आश्रयः वर्तते तस्य कर्मसंज्ञा, किन्तु कर्तृकर्मद्वारा क्रियायाः यः आश्रयः, थ्रू इति आङ्ग्लभाषायां वदामः वयं, THROUGH, थ्रू, एवञ्च कर्तृकर्मद्वारा क्रियायाः यः आश्रयः तस्य आश्रयस्य अधिकरणसंज्ञा विधीयते। सूत्रं भवति आधारोऽधिकरणम्, तस्य आधारस्य कर्तृसंज्ञा अधिकरणसंज्ञा भवति। अधिकरणे सप्तमी विभक्तिः भवति। इदम् अधिकरणं त्रिविधं वर्तते, औपश्लेषिकं, वैषयिकम्, अभिव्यापकम्। औपश्लेषिकस्य उदाहरणं वर्तते कटे शेते, आसने आस्ते, याने आस्ते, एवम् उदाहरणानि सन्ति। उपश्लेषः तत्र सम्बन्धः भवति, सम्बन्धः। देवदत्तः कटे शेते इत्युक्ते देवदत्तस्य कटस्य च सम्बन्धः भवति। आश्रयता सम्बन्धेन तत्र कटः वर्तते, आश्रयता सम्बन्धेन कटः वर्तते तत्र। और देवदत्तस्य कटेन सह सम्बन्धः जातः अस्ति, शरीरस्य सम्पर्कः। ईदृशम् अधिकरणम् औपश्लेषिकम् इत्युच्यते। वैषयिकं, मोक्षे इच्छा अस्ति, ज्ञाने रुचिः अस्ति, मम विद्यायां रुचिः अस्ति, नाम मोक्षे इच्छा अस्ति नाम मोक्षविषये इच्छा अस्ति इति अर्थः। ज्ञाने इच्छा अस्ति नाम ज्ञानविषये इच्छा अस्ति इत्यर्थः। इदं वैषयिकम् अधिकरणम्। तृतीयम् अधिकरणं भवति अभिव्यापकम्। अभिव्यापकं नाम तिलेषु तैलं, गुडे माधुर्यं, जले शैत्यम्, अग्नौ दाहः, एतानि सर्वाणि उदाहरणानि अभिव्यापकस्य अधिकरणस्य सन्ति। अभिव्यापकं नाम पश्यन्तु, तिले तैलं वर्तते, तिले तैलम् एकस्मिन् भागे नास्ति, यावान् तिलः वर्तते सर्वत्रापि तैलं वर्तते। अतः सर्वात्मना तैलस्य सम्बन्धः तिलपदार्थेन सह वर्तते। अभिव्याप्य वर्तते तैलं तिले, न तु एकस्मिन् प्रदेशे, न तु एकस्मिन् अंशे। अतः इदं यद् अधिकरणं वर्तते इदम् अभिव्यापकं भवति। गुडे माधुर्यं, गुडे माधुर्यम् एकस्मिन् स्थाने नास्ति, संपूर्णे गुडे माधुर्यं वर्तते। माधुर्यम् अभिव्याप्य वर्तते गुडम्, अतः गुडः अभिव्यापकस्य अधिकरणस्य उदाहरणं। गुडे माधुर्यं, तिले तैलं, जले शैत्यं, जले शैत्यम् एकस्मिन् अंशे अस्ति अन्यस्मिन् अंशे नास्ति इति न। अग्नौ दाहः, एकस्मिन् अंशे अग्नौ दाहः अस्ति अन्यस्मिन् अंशे नास्ति इति न। अग्निम् अभिव्याप्य वर्तते दाहः, अतः दाहस्य अभिव्यापकम् अधिकरणं भवति अग्नि। अतः एवं रूपेण आधारोऽधिकरणम् इति सूत्रेण कर्तृकर्मद्वारा क्रियायाः आधारस्य अधिकरणसंज्ञा भवति, अधिकरणे च सप्तमी विभक्तिः भवति। एतावता अतिसंक्षेपेण कारकाणां परिचयः जातः। मम कृते अयम् अवकाशः संस्कृतपरिषदा कल्पितः।
अतः तस्यै परिषदे धन्यवादान् उक्त्वा अहं विरमामि। साधु यशस्वी अल्पे समये एकहोरावधौ कारकप्रकरणस्य सम्पूर्णं यत् भवति तत् सर्वम् अपि अत्र भवता उपस्थापितम् अस्ति। जानीमः वयं कारकप्रकरणस्य एकैकस्य सूत्रस्य एकहोरावधौ वयं पाठयामः कक्षासु, किन्तु एकहोरावधौ कारकप्रकरणस्य समस्तस्य कारकप्रकरणस्य वैशिष्ट्यम् अत्र वक्तव्यमिति चेत् अत्यन्तं क्लिष्टं भवति। तथापि भवता अत्र सम्यक्तया सरलतया रीत्या यथा सर्वे अपि अवगन्तुं पारयन्ति तथा आदौ कारकम् इत्यस्य लक्षणं महाभाष्ये कथमुक्तं, भट्टेन किमुक्तं, तदनन्तरं भट्टोजीदीक्षितेन कथम् अस्य लक्षणं प्रतिपादितम्, एवं रीत्या कारकम् इत्यस्य लक्षणं, तदनन्तरं कारकाणि षड् भवन्ति, विभक्तः सप्त भवन्ति, एवं कथं भवति, एतयोः द्वयोः मध्ये कथं भेदः इति तदपि भवता सम्यक् उक्तं। तदनन्तरम् षष्ठीविभक्तेः वैशिष्ट्यं, तदनन्तरं प्रथमा विभक्ति, एवं तदनन्तरम् एकैकस्य कारकस्य कर्म, करण, संप्रदान, अपादान, अधिकरण, एवं पञ्च कारकाणाम् अपि वैशिष्ट्यम् अत्यन्तं सरलया रीत्या अत्र त्वया उपस्थापितम् अस्ति। धन्यः असि भवान्। इदानीम् अत्र अस्माकं ज्येष्ठाः वर्तन्ते, शशिरेखा महोदया, एवञ्च कुसुमकुमारी महोदया, पार्थसारथी महोदयाः, एतेषां वयं वचनानि शृणुमः। अवश्यम् अवश्यम्। धन्यवादः आमाशय, धन्यवादः। यस् यस्, नमस्कारः। बहु समीचीनया रीत्या उक्तं। नमस्कारः यशस्वी। नमस्ते नमस्ते एकेन महाभागा। वाक्येन वदामि, धन्याः खलु तव छात्राः सर्वे, धन्याः तव छात्राः सर्वे इति धन्योऽस्मि, मम वचनानि। धन्योऽस्मि भवतीनाम् अभिनन्दनैः। अतीव समीचीनतया सर्वेषां कृते संतोष कुमारः, एतादृशाः उपन्यासाः बहवो भवेयुः इति मम अभिप्रायः। यतोहि अतीव द्राक्षापाक संमितं वर्तते तस्य तत्र वचनं, व्याकरणं व्याघ्रमुखम् इत्यादिकम् उच्यते, किन्तु यशस्वी महाभागेन तत्र गोमुखत्वम् आनीतम्। अत एव अतीव साधुरूपेण तत्र तत् प्रस्तुतीकृतम्। अतः धन्यवादाः, आशिषः सर्वमपि दीयते। धन्योऽस्मि महाभागाः, धन्योऽस्मि भवतीनाम् अभिनन्दनैः। उत्तमम् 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 उत्तमम्। इतोपि सन्ति वा? భరద్వాజ్ किमपि ज्ञातुमिच्छसि? సార్ నేను మాట్లాడతాను సార్. మాట్లాడండి అమ్మా, కుసుమ కుమార్ గారు మాట్లాడండి. కుసుమ కుమార్ గారు టు స్పీక్ అన్నారు, మాట్లాడుతున్నాను సార్. చెప్పండి. యశస్వి సార్థక నామధేయుడివి నాన్న. ధన్యవాదాలు. సంతులం పచతి అని మీరు హార్డ్ ని సాఫ్ట్ చేసింది చెప్పారు చూసారా, మీ గ్రామర్ కూడా మాకు పచతి అయిపోయింది, సంతులం పచతి లాగా. చాలా బాగుంది నాన్న. అసలు ఎంత బాగుందంటే అసలు గ్రామర్ క్లాస్ లా అనిపించలేదు, అంత అద్భుతంగా ఉంది. గ్రామర్ అంటే కొరుకుడు పడదేమో అనుకుంటాము, చక్కగా జీర్ణం చేసుకున్నాం. నాలాంటి వాళ్ళు అలా అనుకోనివ్వరు. కరెక్ట్ సార్, కరెక్ట్. చాలా బాగుంది సార్, ఎక్సలెంట్. ఓకే ఓకే శ్రీనివాస్ సార్. యశస్వి గారికి నమస్కారం. మీరు నిండుగా ఉన్నారు, మీ సబ్జెక్ట్ కూడా నిండుగానే ఉన్నది. చాలా సంతోషం. అయితే సార్ చెప్పినట్టు ఎంఏలో షడ్విధ కారకాలు చదువుకున్నప్పుడు జ్ఞాపకం వస్తున్నది ఈ సంప్రదానం అంటే త్యాగోద్దేశం సంప్రదానం రాబడం అని చెప్పి మనకు. ఇంకోటి
కర్తృత్వ కర్మ అన్నప్పుడు గ్రామం గచ్చ తృణం పృష్యోదని ఇవన్నీ కొన్ని అన్ని అవన్నీ జ్ఞాపకం వస్తున్నాయి సార్. సార్ ధన్యవాదాలు. మళ్ళా జ్ఞాపకం వస్తుంది. నమస్కారం సార్. మీ అందరికీ ధన్యవాదాలు. ధన్యవాదాలు. సుమేధ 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 దృశ్యతే అత్ర సుమేధ महोदय नमस्ते सर। एतेषां महोदयानां विषये यथा परिचये उक्तं कृतभूरि परिश्रमाः तच्च एतेषां भूरि परिश्रमित्वम् अस्माभिः श्रुतं। तर्हि एतेषां व्याख्यानेन ज्ञातं यदि वक्ता एव न केवलं कृतभूरि परिश्रमः भवेत् अपि तु श्रोतापि यदि भूरि परिश्रमः भवेत् तर्हि एतेषां विषयाणां सुगम अवबोधः भवति। इति उक्त्वा एतेषां महोदयानाम् अभिनन्दनानि भूरिशः। धन्यवादकथनं तु औपचारिकमात्रं भवति मम। एते अन्वर्थनामानं स्युः जीवने सदैव अग्रे सारयुः। अस्तु अस्तु तथैव अनुगृहीतोऽस्मि। एते अन्वर्थनामानं अस्तु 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 सुमेधा पार्थसारथी महोदयाः। महोदय प्रणामः महोदय। वैयाकरणिः निगूढरत्नानि बहिः आनयन्ति। बहु शोभनम्। ओके रैट् रैट्। अस्माकमपि किञ्चित् अवकाशः दीयते चेत् वयमपि अवश्यं सा निरीक्षा अय्ययो वयं तु निरीक्षन्तः स्मः भवतां वाक्यानि श्रोतुम्। अस्तु यशस्वी बहु उत्तमं वर्तते व्याख्यानं। यथा कुसुमकुमारी महोदयया उक्तं तथा व्याकरणम् इव व्याकरणं क्लिष्टं भवति इति सर्वे वदन्ति। तथा नैव भवति इति सर्वथा कक्षासु वदामि। इदानीं भवता अपि अत्यन्त समीचीनया रीत्या अत्र उपस्थापितमस्ति सावधानेन। ओ एक्सलेंट एक्सलेंट एक्सलेंट। ओके संतोष अग्रे नयतु। मम किञ्चित् निवेदनं वर्तते आचार्याः। वदतु। एतानि व्याख्यानानि प्रत्यक्षं भवन्ति चेत् इतोपि लाभान्विताः भविष्यन्ति। लाभान्विताः भवन्ति। यस् सत्यं सत्यं सत्यं। प्रयत्नं कुर्मः। वक्तुरपि उत्साहाधिक्यं भवति। यस् यस् तर्हि प्रत्यक्षं उत्साहवर्धनाय सत्यं सत्यं सत्यं। श्रद्धा वर्धनाय अपरं ममापि निवेदनं वर्तते।